ॐ श्रीविष्णवे नमः। अथ श्रीविष्णुसहस्रनाम स्तोत्रम्। ध्यानम्। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं सर्वलोकैकनाथम्। ॐ विश्वं विष्णो वसटकारो भूतभव्या भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभो विश्वकर्मा मनुस्त्वष्टा स्थविष्ठा स्थविरो ध्रुवः आग्रह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञाकृतिरात्मवान् सुरेशः सरलं शर्मा विस्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धे सर्वादिरच्युतः दशाकपिरमेयात्मा सर्वयोगाविनिःसृतः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवः अमृतः शाश्वस्थाणुर्वरारोहो महातपाः सर्वदः सर्वविद्भानो विश्वकसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्ब्रोहः चतुर्दंष्टा चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः सुचेरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यवपुः श्रीमान् मेयात्मा महादृधिक् महेश्वासो महीभरता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्या पराक्रमः निमिषो निमिषहस्रग्वी वाचस्पतिरुदारधे अग्रणैर्ग्रामणैः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो नृवृत्तात्मा संवृतः सम्प्रमर्दनः अह संवर्धको वह्निर्निलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्भ्रभो सतकर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः सृष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषो। वृकोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिभिष्टाप्रकाशनः ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः ऋद्धा स्पाष्टाक्षरो मन्त्रश्चन्द्रासुरभास्करोद्युतिः अमृतांशोद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्म पराक्रमः भूतभव्या भवन्नाथ पवनः पवनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभो युगादिकृद्दुगावर्तो नैकमायो महासनः अदृश्यो वृक्तरूपश्च सहस्रजिदनन्तजेत् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुरमहीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपाण्डिधीरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो रातिदेवः पुरन्दरः अशोकस्तारणस्तारः सूरः सौरिर्जनेश्वरः अनुकूलः सतावरतः पद्मे पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महद्धिरृद्धो वृद्धात्मा महक्षो गरुडध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः बिच्छरो रोहितो मार्गो हेतुर्दामोदरः सः महेधरो महाभागो वेगवानामितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धे परम स्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोच्छयः ऋतुः सुदर्शनः कालः परमेष्ठि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्ठो भूधर्मायूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वावसो वापि नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वरः धर्मकुब्धर्मकृद्धर्मे सदसच्छरमच्छरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूत महेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोऽमृतवः सोमः पुरोजितः पुरुषोत्तमः विनयो जयः सत्यसन्ध्यो दशारहः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधेरनन्तात्मा महोदधेशयोऽन्तकः अजो महारहः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधा स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगानन्दे वनमाले हलायुधा आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिवस्प्रक्सर्वद्रव्याशो वाचस्पतिर्यो निजः त्रिसामा सामघः सामा निर्बाणं भेखजं भ्रेक् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः पायणम्। शुभाङ्गः शान्तिदः श्रेष्ठा कौमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ती निर्वृत्तात्मा संक्षेत्ता क्षेमकृच्छभः श्रीवत्सवच्छा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वच्छः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा सतकीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर्निशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विर्शोकः शोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः मृद्दुम्नो मितविक्रमः कालनेमे निहावीरः शौर्यजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामे कान्तः कृतागमः अनिर्देश्य वपुर्विष्णो वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा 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 विवर्धनः ब्रह्मविद् ब्रह्मणो ब्राह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्या स्तव्यप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकेतरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसो मनाहविः सद्गतिः सत्कृतिः सत्ता सदभूतिः सत्परायणः सूरसेनो यदो श्रेष्ठा सन्निवासा सुयामुनः भूतावासो वासुदेवः सर्वासुनीलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः सदाननः एको नैकः सभाकः किं यत्तत्पदमनुत्तमं लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो घृताशीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सप्तमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहोश्चतुर्ब्रूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदा विदेकपात् समावर्तो निर्वृत्तात्मा दुर्जयो दुरितिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गः सुतन्तोस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महद्रदो महागरतो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृतः सिद्धः शत्रुजिच्छत्रुतापनः निग्रोधो दुम्बरो स्वस्थश्चाणुर्रान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नघो चिन्त्यो भयत्कृतभयनाशनः अरुणबृहत्कुशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वाधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहूर्हः प्रियकृतापीतिवर्धनः विहाय सगते ज्योतिः सुरुचिर्हुत बुग्विभो रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदा वर्षे लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति। स्वस्ति भुक्स्वस्ति दक्षिणः। आरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणावरः विदत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः लक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्री जितमन्युर्भयापः चतुरस्त्रो गभीरात्मा विदिशो व्यदिशो दिशः। अनादिभूर्भुवो लक्ष्मी सोवीरो सुचिराङ्गदः जननो जनजनमादिर्भीमो भीम पराक्रमः। आधारनिलयो धाता पुष्पः सा प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवापणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भूर्भुवः स्वस्तरोस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृग् यज्ञकृद् यज्ञे यज्ञभोग यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्या मन्नमानान्द एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः सृष्टा स्थितिच्छा पापनाशनः। शङ्खवृन्नन्दकी चक्रे शार्ङ्गधन्वा गदाधरः स्थाङ्गपाणिर्रक्षोभ्यः सर्वप्राहुर्णायुधः सर्वप्राहुर्णायुधः। ॐ विश्वं विष्णो वसटकारो भूतभव्या भवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो हृषीकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठा स्थविरो ध्रुवः। आग्रह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञाकृतिरात्मवान्। सुरेशः सरलं शर्मा विस्वरेता प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धे सर्वादिरच्युतः। दशाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुरो वसुमनः सत्यः समात्मा संमितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवः। अमृतः शाश्वस्थाणुर्वरारोहो महातपाः सर्वदः सर्वविद्भानो विश्वकसेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः। चतुरात्मा चतुर्ब्रोहः चतुर्दंष्टा चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः सुचेरुर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देश्यवपुः श्रीमान् मेयात्मा महादृधिक् महेश्वासो महीभरता श्रीनिवासः सतां गतिः। अनिरुद्धासुरानन्दो। गोनन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः। हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः। अजो दुर्मर्षणः शास्ता विस्तृतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्या पराक्रमः। निमिषो निमिषहस्रग्वी वाचस्पतिरुदारधे। अग्रणैर्ग्रामणैः श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो नृवृत्तात्मा संवृतः सम्प्रमर्दनः। अह संवर्धको वह्निर्निलो धरणीधरः। सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्प्रभो। सतकर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः सृष्टकृच्छुचिः। सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिभिष्टा प्रकाशनः। ओजस्तेजो धृतिधरः प्रकाशात्मा प्रतापनः। ऋद्धा स्पाष्टाक्षरो मन्त्रश्चन्द्रासुरभास्करोद्युतिः। अमृतांशोद्भवो भानुः ससबिन्दुः सुरेश्वरः। औषधं जगतः सेतुः सत्यधर्म पराक्रमः। भूतभव्या भवन्नाथ पवनः पवनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभो। युगादिकृद्दुगावर्तो नैकमायो महासनः। अदृश्यो वृक्तरूपश्च सहस्रजिदनन्तजेत्। इष्टो विशिष्टः सृष्टिष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुरमहीधरः। अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः। अपाण्डिधीरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानो रातिदेवः पुरन्दरः। अशोकस्तारणस्तारः सौरः सौरिर्जनेश्वरः। अनुकूलः सतावरतः पद्मे पद्मनिभीक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत्। महद्धिरऋद्धो वृद्धात्मा महक्षो गरुडध्वजः। अतुलः सर्वो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विच्छरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो वेगवानामितासनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः। परर्धे परम स्पष्टस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्माविदुत्तमः। वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोच्छयः। ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम्। अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णः स्थविष्ठो भूधर्मायूपो महामखः। नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः समीहनः। यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः स्वावसो वापि नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वरः। धर्मकुब्धर्मकृद्धर्मे सदसच्छरमच्छरम्। अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोपाः। बुद्धिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतवः सोमः पुरोजितः पुरुषोत्तमः। विनयोजयः सत्यसन्ध्यो दशारहः सात्वतां पतिः। जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः। अम्भो निधेरनन्तात्मा महोदधेशयोऽन्तकः। अजो महारहः स्वाभाव्यो जितामित्रः प्रमोदनः। आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः। त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्दः सुषेणः कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधा स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः। भगवान् भगानन्दे वनमाले हलायुधा। आदित्यो ज्योतिरादित्यः सहिष्णुर्गति सत्तमः। सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः। दिवस्पृक् सर्वद्रव्याशो वाचस्पतिर्योनिजः। त्रिसामा सामघः सामा निर्माणं भेखजं भ्रेक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिः पायणम्। शुभाङ्गः शान्तिदः श्रेष्ठा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिर्वर्ति निर्वृत्तात्मा सङ्क्षेत्ता क्षेमकृच्छभः। श्रीवत्सवच्छा श्रीवासः श्रीपतिः श्रीमताम्बरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः। श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः। स्वच्छः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजेतात्मा विधेयात्मा सतकीर्तिश्छिन्न संशयः। उदीर्णः सर्वतश्चक्षुर्निशा शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विर्शोकः शोकनाशनः। अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः मृद्दुम्नो मितविक्रमः। कालनेमे निहावीरः शौरिर्सूर्यजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः। कामदेवः कामपालः कामे कान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा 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 विवर्धनः। ब्रह्मविद् ब्रह्मणो ब्राह्मे ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्या स्तव्यप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकेतुर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसो मनाहविः। सद्गतिः सत्कृतिः सत्ता सदभूतिः सत्परायणः। सूरसेनो यदो श्रेष्ठा सन्निवासा सुयामुनः। भूतावासो वासुदेवः सर्वासु नीलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान्। अनेकमूर्तिरव्यक्तः शतमूर्तिः सदाननः। एकोनैकः सभाकः किं यत्तत्पदमनुत्तमम्। लोकबन्धुरलोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदे। वीरः विषमः शून्यो घृतासेरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्यः सप्तमेधाधराधरः। तेजो वृषो धृतिधरः सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहो चतुर्ब्रूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्भेदा विदेकपात्। समावर्तो निर्वृत्तात्मा दुर्जयो दुरितिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गः सुतन्तोस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महद्हृदो महागरतो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः निग्रोधो दुम्बरो स्वस्थश्चाणुर्रान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिर्नघोचिन्त्यो भयत्कृतभयनाशनः अरुणबृहत्कुशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वाधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रमणः क्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाहूर्हः प्रियकृता प्रीतिवर्धनः विहाय सगते ज्योतिः सुरुचिर्हुत बुग्विभो रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णा सदा वर्षे लोकाधिष्ठानमद्भुतः सनात सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आरौद्रः कुण्डली चक्रे विक्रम्योर्जितशासनः शब्दातिगः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणावरः विदत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः लक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्री जितमन्युर्भयापः चतुरस्त्रो गभीरात्मा विदिशो विदिशो दिशः अनादिभूर्भुवो लक्ष्मी सोवीरो सुचिराङ्गदः जननो जनजनमादिर्भीमो भीम पराक्रमः आधारनिलयो धाता पुष्पः सा प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवापणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युर्जरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृग् यज्ञकृद् यज्ञे यज्ञभोग यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्या मन्यमानान्द एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकी नन्दनः सृष्टा स्थितिच्छा पापनाशनः शङ्खवृन्नन्दकी चक्रे शार्ङ्गधन्वा गदाधरः स्थाङ्गपाणिर्रक्षोभ्यः सर्वप्राहुर्णायुधः सर्वप्राहुर्णायुधः। ॐ इति श्री विष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम्। ॐ इदं श्री विष्णवे नमः। ॐ श्री लक्ष्मीनारायणाभ्यां नमः।